श्रीनारायण उवाच शक्तिरुत्कीर्तनं श्रुत्वा सावित्री यमवक्त्रतः साश्रुनेत्रा सपुलकां यमं पुनरुवाच सा। सावित्री उवाच शक्तिरुत्कीर्तनं धर्मं सकलोद्धारकारणं श्रोत्रिणां चैव वक्तॄणां जन्म मृत्यु जराहरं दानवानां च सिद्धानां तपसां च परं पदं योगानां चैव वेदानां कीर्तनं सेवनं विभो मुक्तित्वमरत्वं च सर्वसिद्धित्वमेव च श्रीशक्तिसेवकस्यैव कलां नार्हन्ति षोडशीं भजामि केन विधिना वद वेद विदांवर शुभकर्म विपाकं च श्रुतं नृणां मनोहरं कर्माशुभ विपाकं च तन्मे व्याख्यातुमर्हसि इत्युक्त्वा च सती ब्रह्मन् भक्ति नम्रात्मकं धरां तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च। सावित्री उवाच तपसा धर्ममाराध्य पुष्करे भास्करः पुरां धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनमिति तं प्रणमाम्यहम् येनान्तश्चक्रितो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तां यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यज्जनमा ब्रह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनामो यमं मुनिं यमस्तां शक्तिभजनं कर्म पावकमुवाचः इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितं। श्रीनारायण उवाच शक्तिरुत्कीर्तनं श्रुत्वा सावित्री यमवक्त्रतः साश्रुनेत्रा सपुलकां यमं पुनरुवाच सा। सावित्री उवाच शक्तिरुत्कीर्तनं धर्मं सकलोद्धारकारणं श्रोत्रिणां चैव वक्तॄणां जन्म मृत्यु जराहरं दानवानां च सिद्धानां तपसां च परं पदं योगानां चैव वेदानां कीर्तनं सेवनं विभो मुक्तित्वमरत्वं च सर्वसिद्धित्वमेव च श्रीशक्तिसेवकस्यैव कलां नार्हन्ति षोडशीं भजामि केन विधिना वद वेद विदांवर शुभकर्म विपाकं च श्रुतं नृणां मनोहरं कर्माशुभ विपाकं च तन्मे व्याख्यातुमर्हसि इत्युक्त्वा च सती ब्रह्मन् भक्ति नम्रात्मकं धरां तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च। सावित्री उवाच तपसा धर्ममाराध्य
पुष्करे भास्करः पुरां धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहं समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनमिति तं प्रणमाम्यहं येनान्तश्चक्रितो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहं बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहं तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तां यमं प्रणमाम्यहं स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहं यज्जनमा ब्रह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनामो यमं मुनिं यमस्तां शक्तिभजनं कर्मपावकमुवाचः इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितं। श्रीनारायण उवाच शक्तेरुत्कीर्तनं श्रुत्वा सावित्री यमवक्त्रतः साश्रुनेत्रा सपुलकां यमं पुनरुवाच सा सावित्री उवाच शक्तेरुत्कीर्तनं धर्मं सकलोद्धारकारणं श्रोतॄणां चैव वक्तॄणां जन्म मृत्यु जराहरं दानवानां च सिद्धानां तपसां च परं पदं योगानां चैव वेदानां कीर्तनं सेवनं विभो मुक्तित्वमरत्वं च सर्वसिद्धित्वमेव च श्रीशक्तिसेवकस्यैव कलां नार्हन्ति षोडशीं भजामि केन विधिना वद वेदविदां वर शुभकर्म विपाकं च श्रुतं नृणां मनोहरं कर्माशुभ विपाकं च तन्मे व्याख्यातुमर्हसि इत्युक्त्वा च सती ब्रह्मन् भक्तिनम्रात्मकं धरां तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च सावित्र्युवाच तपसा धर्ममाराध्य पुष्करे भास्करः पुरां धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहं समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनमिति तं प्रणमाम्यहं येनान्तश्चक्रितो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहं बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहं तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तां यमं प्रणमाम्यहं स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहं यज्जनमा ब्रह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म
तमीशं प्रणमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनामो यमं मुनिं यमस्तां शक्तिभजनं कर्मपावकमुवाचः इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितं। श्रीनारायण उवाच शक्तिरुत्कीर्तनं श्रुत्वा सावित्री यमवक्त्रतः साश्रुनेत्रा सपुलकां यमं पुनरुवाच सा सावित्र्युवाच शक्तिरुत्कीर्तनं धर्मं सकलोद्धारकारणं श्रोतॄणां चैव वक्तॄणां जन्ममृत्युजराहरं दानवानां च सिद्धानां तपसां च परं पदं योगानां चैव वेदानां कीर्तनं सेवनं विभो मुक्तित्वमरत्वं च सर्वसिद्धित्वमेव च श्रीशक्तिसेवकस्यैव कलां नार्हन्ति षोडशीं भजामि केन विधिना वद वेदविदां शुभकर्म विपाकं च श्रुतं नृणां मनोहरं कर्माशुभ विपाकं च तन्मे व्याख्यातुमर्हसि इत्युक्त्वा च सती ब्रह्मन् भक्तिनम्रात्मकं धरां तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च सावित्र्युवाच तपसा धर्ममाराध्य पुष्करे भास्करः पुरां धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनमिति तं प्रणमाम्यहम् येनान्तश्चक्रितो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यज्जनमा ब्रह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनामो यमं मुनिं यमस्तां शक्तिभजनं कर्मपावकमुवाचः इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितं। श्रीनारायण उवाच शक्तिरुत्कीर्तनं श्रुत्वा सावित्री यमवक्त्रतः साश्रुनेत्रा सपुलकां यमं पुनरुवाच सा सावित्र्युवाच शक्तिरुत्कीर्तनं धर्मं सकलोद्धारकारणं श्रोतॄणां चैव वक्तॄणां जन्ममृत्युजराहरं दानवानां च सिद्धानां तपसां च परं पदं योगानां चैव वेदानां कीर्तनं सेवनं विभो मुक्तित्वमरत्वं च सर्वसिद्धित्वमेव च श्रीशक्तिसेवकस्यैव
कलां नार्हन्ति षोडशीं भजामि केन विधिना वद वेदविदां वर शुभकर्म विपाकं च श्रुतं नृणां मनोहरं कर्माशुभ विपाकं च तन्मे व्याख्यातुमर्हसि इत्युक्त्वा च सती ब्रह्मन् भक्तिनम्रात्मकन्धरां तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च सावित्र्युवाच तपसा धर्ममाराध्य पुष्करे भास्करः पुरां धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनमिति तं प्रणमाम्यहम् येनान्तश्चक्रितो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तां यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यज्जनमा ब्रह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनामो यमं मुनिं यमस्तां शक्तिभजनं कर्म पावकमुवाचः इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितं श्रीनारायण उवाच शक्तेरुत्कीर्तनं श्रुत्वा सावित्री यमवक्त्रतः सास्त्रुनेत्रा सपुलकां यमं पुनरुवाच सा सावित्र्युवाच शक्तेरुत्कीर्तनं धर्मं सकलोद्धारकारणं श्रोतॄणां चैव वक्तॄणां जन्म मृत्यो जराहरं दानवानां च सिद्धानां तपसां च परं पदं योगानां चैव वेदानां कीर्तनं सेवनं विभो मुक्तित्वमरत्वं च सर्वसिद्धित्वमेव च श्रीशक्तिसेवकस्यैव कलां नार्हन्ति षोडशीं भजामि केन विधिना वद वेदविदां वर शुभकर्म विपाकं च श्रुतं नृणां मनोहरं कर्माशुभ विपाकं च तन्मे व्याख्यातुमर्हसि इत्युक्त्वा च सती ब्रह्मन् भक्तिनम्रात्मकन्धरां तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च सावित्र्युवाच तपसा धर्ममाराध्य पुष्करे भास्करः पुरां धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनमिति तं प्रणमाम्यहम् येनान्तश्चक्रितो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च
तं कालं प्रणमाम्यहम् तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तां यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यज्जनमा ब्रह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनामो यमं मुनिं यमस्तां शक्तिभजनं कर्म पावकमुवाचः इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठे नित्यं भक्ति समन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितं। श्रीनारायण उवाच शक्तिरुत्कीर्तनं श्रुत्वा सावित्री यमवक्त्रतः साश्रुनेत्रा सपुलका यमं पुनरुवाच सा सावित्र्युवाच शक्तिरुत्कीर्तनं धर्मं सकलोद्धारकारणं श्रोतॄणां चैव वक्तॄणां जन्म मृत्यु जराहरं दानवानां च सिद्धानां तपसां च परं पदं योगानां चैव वेदानां कीर्तनं सेवनं विभो मुक्तित्वमरत्वं च सर्वसिद्धित्वमेव च श्रीशक्तिसेवकस्यैव कलां नार्हन्ति षोडशीं भजामि केन विधिना वद वेद विदांवर शुभकर्म विपाकं च श्रुतं नृणां मनोहरं कर्माशुभ विपाकं च तनमे व्याख्यातुमर्हसि इत्युक्त्वा च सती ब्रह्मन् भक्तिनम्रात्मकं धरां तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च सावित्र्युवाच तपसा धर्ममाराध्य पुष्करे भास्करः पुरां धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनमिति तं प्रणमाम्यहम् येनान्तश्चक्रितो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तां यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यज्जनमा ब्रह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनामो यमं मुनिं यमस्तां शक्तिभजनं कर्म पावकमुवाचः इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। श्रीनारायण उवाच शक्तिरुत्कीर्तनं श्रुत्वा सावित्री यमवक्त्रतः साश्रुनेत्रा सपुलका यमं पुनरुवाच सा
सावित्र्युवाच शक्तिरुत्कीर्तनं धर्मं सकलोद्धारकारणं श्रोत्रिणां चैव वक्तॄणां जन्ममृत्युजराहरं दानवानां च सिद्धानां तपसां च परं पदं योगानां चैव वेदानां कीर्तनं सेवनं विभो मुक्तित्वमरत्वं च सर्वसिद्धित्वमेव च श्रीशक्तिसेवकस्यैव कलां नार्हन्ति षोडशीं भजामि केन विधिना वद वेद विदांवर शुभकर्म विपाकं च श्रुतं नृणां मनोहरं कर्माशुभ विपाकं च तन्मे व्याख्यातुमर्हसि इत्युक्त्वा च सती ब्रह्मन् भक्तिनम्रात्मकन्धरां तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च सावित्र्युवाच तपसा धर्ममाराध्य पुष्करे भास्करः पुरां धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहं समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनमिति तं प्रणमाम्यहं येनान्तश्चक्रितो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहं बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहं तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहं स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहं यज्जनमा ब्रह्मणोंशेन ज्वलन्तं ब्रह्म तेजसां यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनामो यमं मुनिं यमस्तां शक्तिभजनं कर्मपावकमुवाचः इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितं। श्रीनारायण उवाच शक्तिरुत्कीर्तनं श्रुत्वा सावित्री यमवक्त्रतः साश्रुनेत्रा सपुलकां यमं पुनरुवाच सा सावित्र्युवाच शक्तिरुत्कीर्तनं धर्मं सकलोद्धारकारणं श्रोत्रिणां चैव वक्तॄणां जन्ममृत्युजराहरं दानवानां च सिद्धानां तपसां च परं पदं योगानां चैव वेदानां कीर्तनं सेवनं विभो मुक्तित्वमरत्वं च सर्वसिद्धित्वमेव च श्रीशक्तिसेवकस्यैव कलां नार्हन्ति षोडशीं भजामि केन विधिना वद वेद विदांवर शुभकर्म विपाकं च श्रुतं नृणां मनोहरं कर्माशुभ विपाकं च तन्मे व्याख्यातुमर्हसि इत्युक्त्वा च सती ब्रह्मन् भक्तिनम्रात्मकन्धरां तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च सावित्र्युवाच तपसा धर्ममाराध्य पुष्करे भास्करः पुरां धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहं समता सर्वभूतेषु
यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनमिति तं प्रणमाम्यहम् येनान्तश्चक्रितो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तां यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यज्जनमा ब्रह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनामो यमं मुनिं यमस्तां शक्तिभजनं कर्म पावकमुवाचः इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितं श्रीनारायण उवाच शक्तिरुत्कीर्तनं श्रुत्वा सावित्री यमवक्त्रतः सास्त्रुनेत्रा सपुलका यमं पुनरुवाच सा सावित्र्युवाच शक्तिरुत्कीर्तनं धर्मं सकलोद्धारकारणं श्रोतॄणां चैव वक्तॄणां जन्म मृत्यु जराहरं दानवानां च सिद्धानां तपसां च परं पदं योगानां चैव वेदानां कीर्तनं सेवनं विभो मुक्तित्वमरत्वं च सर्वसिद्धित्वमेव च श्रीशक्तिसेवकस्यैव कलां नार्हन्ति षोडशीं भजामि केन विधिना वद वेद विदांवर शुभकर्म विपाकं च श्रुतं नृणां मनोहरं कर्माशुभ विपाकं च तनमे व्याख्यातुमर्हसि इत्युक्त्वा च सती ब्रह्मन् भक्तिनम्रात्मकं धरां तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च सावित्र्युवाच तपसा धर्ममाराध्य पुष्करे भास्करः पुरां धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनमिति तं प्रणमाम्यहम् येनान्तश्चक्रितो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तां यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यज्जनमा ब्रह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनामो यमं मुनिं यमस्तां शक्तिभजनं कर्म पावकमुवाचः
इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्।